हरिः ओम् आकृष्णेन रजसा वर्धमानो निवेशन्नमृतन्मर्त्यम् च हिरण्यजेन सविता रथेन देवो जातिभुवनानि पश्यन् आदित्यस्य नमस्कार्ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। चरणकमले चन्दनं समर्पयामि। श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। चन्दनस्योपरि अक्षतान् समर्पयामि। ॐ अक्षतं